व्याख्या मुद्रां कर सरसिजय पुस्तकं शंखचक्रे बिभ्रद्भिन्न स्फटिक रुचिरे पुंडरीके निषण्णः अम्लान श्रीरमृत विशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघ महिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः। एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य विचारः प्रचलति। अद्य ओमांगोश्च उस्य पदान्तात् अव्यक्तानुकरणस्यात् इतौ नामिरडितान्तस्य तु वा अकस्सवर्णे दीर्घः इत्येतेषां सूत्राणां विचारः जायते। तत्र तावत् ओमांगोश्च इति सूत्रं प्रथमं वर्तते, यस्य विषये काशिकाकारः कथयति अत्रापि आद्गुणः इत्यस्मात् सूत्रात् आत् इत्यस्य अनुवृत्तिर्भवति। तेन अवर्णान्तात् ओमि आङि च परतः पूर्वपरयोः स्थाने पररूपमेकादेशो भवति। यथा का ओम इत्यवोचत् इत्यत्र ओम इति परे का इति अवर्णात् ओम इति परे पूर्वस्थाने पररूपे कृते सति कोमित्यवोचत् यो मित्यवोचत् एवं रूपेण प्रयोगाः भवन्ति। एवं आंग विषये आ ऊढ़ा इति ओढ़ा, अद्य ओढ़ा इति अद्योढ़ा, कदा ऊढ़ा एवं एव तत्र आ ऊढ़ा इति ओढ़ा, कदा ऊढ़ा इति कदोढ़ा, तदा ओढ़ा इति तदोढ़ा एवं रूपेण अत्र भवति। अत्र एकः विचारः अत्र करणीयः। किं सामान्येन आङि परे पररूपः कथं न भवति, पररूपं कथं न भवति। यथा देवदत्तः आगच्छति, आगच्छतीत्यत्र आकारः वर्तते। अत्र देवदत्तः आगच्छतीत्यत्र एवं आङ् वर्तते। तथैव आगम्यते इति आगमः, द्रव्यस्य आगमः द्रव्यागमः। अत्र द्रव्यागमः इत्यत्र किं भवतु, आकाशवर्णे दीर्घ इत्यनेन दीर्घो वा भवतु, अथवा ओमांगोश्च इति सूत्रेण अत्र पररूपं वा भवतु। अत्र द्रव्यागमः इत्यत्र दीर्घे कृतेपि द्रव्यागमः इत्येव प्रयोगः स्यात्। पररूपे कृते सत्यपि द्रव्यागमः इत्येव प्रयोगः स्यात्। यतोहि द्रव्य आगम इत्यत्र यदा पररूपं भवति तर्हि द्रव्य घटकस्य आकारस्य आगम इति घटकस्य आकारस्य द्वयोः पूर्वपरयोः स्थाने परस्य रूपं यत् आकार इति तद् भवति, तेन द्रव्यागमः इति सिद्ध्यति। तर्हि अत्र काशिकाकारः आ ऊढ़ा इति ओढ़ा, अद्य ओढ़ा इति अद्योढ़ा, कदा ओढ़ा इति कदोढ़ा, तदा ओढ़ा इति तदोढ़ा एवं भूतानि उदाहरणानि कथम् अत्र दत्तानि तेन इति प्रश्नः उदेति। एतद्विषये विचारणीयमस्ति।
किमस्ति विचारणीयम् यतो हि अद्य ऊढा अद्योढा अत्र ओढा इत्यत्र अन्तादिवच्य इति सूत्रेण अत्र आङ्त्वधर्मः अतिदिश्यते एकादेशे ओकारे तेन ओ इति आङ् भवति तत्र च चरितार्थता भवति एतस्य सूत्रस्य आङ् विषये अतएव अत्र अद्योढा कदोढा तदोढा इति एवं बहुतः प्रयोगाः सिद्ध्यन्ति तर्हि अत्र द्रव्यागमः इत्यत्र कथं न भवति तत्र दीर्घं प्रबाध्य अत्र पररूपमेव भवतु नाम तदा उच्यते यत् यद्यपि आङ् विषये अकासवर्णे दीर्घ इति सूत्रस्य अपबाधः भवति अयम् ओमाङ्गोश्च इदम् ओमाङ्गोश्च इति सूत्रम् तथापि एकः नियमः वर्तते परिभाषारूपः अपवादः यद्यन्यत्र चरितार्थः तर्हि उत्सर्गेण बाधते अत्र कदोढा अद्योढा इत्यादि उदाहरणेषु आङ् विषये ओमाङ्गोश्च इति सूत्रस्य चरितार्थत्वात् तस्य निरवकाशत्वरूपं यत् सामर्थ्यं तत् क्षीणं भवति फलतः अत्र उत्सर्गेण अकस्सवर्णे दीर्घ इति सूत्रेण तद्विषये परत्वात् बाध्यते तस्माद् हेतोः कदोढा अद्योढा तदोढा एवं भूतानि उदाहरणानि अत्र दत्तानि सन्ति इति बोध्यम् इदं सूत्रं वृद्धिरेच इति सूत्रस्य अपवादः तेन अत्र वृद्धिर्न भवति इह तु आर्ष्यात् अर्ष्यात् अद्य अर्ष्यात् अद्यर्ष्यात् इति अकः सवर्णे दीर्घत्वं बाध्यते आर्ष्यात् अर्ष्यात् अत्र आद्गुणः इति गुणः भवति अद्यर्ष्यात् अद्य अर्ष्यात् इति अद्यर्ष्यात् अत्र तु अकः सवर्णे दीर्घस्य प्राप्तिर्भवति अथ च एतस्य ओमाङ्गोसूत्रापि प्राप्तिर्भवति किन्तु अकसवर्णे दीर्घः इति सूत्रम् अत्र ओमाङ्गोसूत्रं बाधते अतः अद्यर्ष्यात् इत्येव भवति अद्य अर्ष्यात् अद्यर्ष्यात् इति अत्र बोध्यम् एवं एतस्य विषये अत्र उक्तं वर्तते काशिका ग्रन्थे पश्यामस्तावत् वयं भाष्य ग्रंथम भाष्यकारः किम् एतद् विषये कथयति स कथयति किमर्थश्चकारः ओमाङ्गोश्च इति चकारः कथं वर्तते उच्यते एङ् इत्यनुकृष्यते एङ् इत्यस्य अनुकर्षणं भवति एङ्गि पररूपेण तस्मात् सूत्रात् अर्थात् एङ् इत्यस्यापि अथ च पररूपम् इत्यस्यापि संपूर्ण सूत्रस्य अनुवर्तनं भवतु नाम एतदर्थम् अत्र चकारः कृतः किं प्रयोजनम् इह मा भूत अद्य आर्ष्यात् अद्यार्ष्यात् कदा अर्ष्यात् कदार्ष्यात् अत्र न भवति उच्यते नैतदस्ति प्रयोजनम् अद्यर्ष्यात् इत्येव भवितव्यम् अद्यार्ष्यात् इति न भवितव्यम् एवं च सौनागाः पठन्ति चो अनर्थकः अनधिकारात् एङ्गः अत्र ओमाङ्गोश्च इति सूत्र विषये
सौनागाः आचार्याः पठन्ति यत्र चकारः न कर्तव्यः सः अनर्थकः वर्तते। अनधिकारात् तस्य एङ्गः अधिकारः न भवति तत्र। अत्र प्रतिपरिधे बलवत्वात् परोऽपि सवर्णदीर्घः अत्र बाधते एतस्मिन् विषये। अत्रापि यतो हि अद्यर्ष्यात् अत्र आर्ष्यात् इति अर्ष्यात् इत्यत्र एकादेशे अन्तादिवचि सूत्रेण आङ्क्तधर्मः आयाति तर्हि आङ्क्तधर्मबलात् अत्र सवर्णदीर्घं प्रवाद्य अत्र परत्वात् प्रवाद्य अत्र अवादत्वात् अत्र पररूपमे भवति इति तात्पर्यं वर्तते। उस्योमाङ्क्ष्वाटः प्रतिषेधः उसी पर रूपे ओमांगोश्चाटः प्रतिषेधो वक्तव्यः। उसी परे ओमांगोश्च आटः प्रतिषेधः औश्रीयात् औढीयात् अत्र आंग पूर्वक उस्र धातोः आंग पूर्वक ऊढ धातोः आंग पूर्वक उखि धातोः अत्र आडागमे सति अत्र न भवति अवर्णात् यदि परे अत्र ओम वर्तते आम ओश्रियात् आम ओढीयात् आ ओंकारीयात् कारीयत् अत्र ओम तो एवं अत्र न भवति। प्रश्नः भवति तर्हि सः प्रतिषेधः वक्तव्यो वा न वा वक्तव्यः। तर्हि प्रतिषेधः वक्तव्यः न वक्तव्यः। कथं न वक्तव्यः? उक्तम् आटश्च इत्यत्र चकारस्य प्रयोजनम् आटोचि परे वृद्धिरेव यथा स्यात्। आटः अचि परे आटश्च इति सूत्रेण वृद्धिर् तत्र बाधिका भवति। तं प्रमादति वृद्धिरेव स्यात् अन्यत् न स्यात् इति कृत्वा तथा न कृतम्। यद्यन्यत् प्राप्नोति तन्मा भूति इत्यर्थः। यत्किमपि प्राप्नोति तन्न भवतु केवलं वृद्धिरेव आटोचि परे भवति एतदर्थम् अत्र तथा प्रतिषेधः न भवति इत्येव रूपेण ज्ञापितम्। अग्रे तावत् सूत्रं वर्तते उस्य पदान्तादि। उस्य पदान्तात् सूत्रस्यापि तात्पर्यं यद् वर्तते तत् काशिकाकारः प्रतिपादयति। अत्रापि आत् इत्यस्य अनुवृत्तिर्भवति। अवर्णान्तात् अपदान्तात् उसी परे पूर्वपरयोः अत्र पररूपमेकादेशः भवति। एतदपि सूत्रम् आद्गुणः इति सूत्रस्य अपवादः भवति। यथा भिन्द्या उस् इत्यवस्थायाम् अत्र पररूपे कृते सति भिन्द्युः एवं छिन्द्या उस् इत्यत्र छिन्द्युः अदा उस् इति अदुः अया उस् इति अयुः एवं एतानि उदाहरणानि सिद्ध्यन्ते। अपदान्तात् किं का उस्रा कोस्रा अत्र का इति अवर्णान्तः अत्र अवर्णान्तं यत् का इति पदं वर्तते तत्र का घटकः यः अवर्णः आकारः सः पदान्तः भवति न तु अपदान्तः इति कृत्वा एतत् सूत्रस्य प्रवृत्तिर्न भवति। एवं का उषिता कोषिता इत्यत्र बोध्यम्। आत् इत्येव चक्रुः अत्र च क्री उस् अबिभि उस् अत्र ओहात् परत्वाभावात् अत्र पररूपं न भवति। फलतः अत्र यणि विभयु अत्र गुणे च कृते सति चक्रुः विभयुः इति रूपं सिद्ध्यति। तो इत्थम् एतस्य सूत्रस्य विषये अत्र प्रतिपादितम्। अधुना वयम् उस्य पदान्तात् इति सूत्रस्य भाष्यग्रन्थं पश्यामः। भाष्यकारः एतद् विषये किं कथयति? भाष्यकारः कथयति अपदान्तादिति किमर्थम्? अपदान्तात् इति कथम् उक्तं वर्तते? केवलं सामान्येनैव स्यात्। यथा आद्गुणा इत्यादि सूत्रेषु वर्तते अवर्णात् अचि परे गुणरूप एकादेशः भवति।
एवमत्रापि अवर्णान्तात् उसी परे पररूप में एकादेशः स्यात् इत्येव सूत्रस्य स्वरूपं स्यात्। किमर्थमत्र अपदान्त इत्युक्तं वर्तते इति प्रश्नः जागर्ति। तत्रोच्यते का उसरा कोस्रा अत्रापि पररूपं न भवेत् इति कृत्वा अत्र अवर्णात् अपदान्तात् इत्युक्तं वर्तते। अपदान्तादिति शक्यम् अकर्तुं कस्मान्न भवति का उसरा कोस्रा अर्थवत् ग्रहणेन अनर्थकस्य ग्रहणम्। अत्र अवर्णत्वं यत् का इत्यत्र वर्तते तत्र तादृश घटकः यः आकारः स अत्र अनर्थकः इति कृत्वा तस्य प्रवृत्तिः अत्र न भवति। अग्रे भाष्यकारः कथयति नैषा परिभाषा इह शक्या विज्ञातुम्। अत्र एषा परिभाषा अत्र विज्ञातुं नैव शक्या। कथमिति इह हि दोषः स्यात् भिन्द्या उस भिन्द्युः। यतो हि अत्र भिन्द्या इत्यत्र य इति अत्र अर्थवत् वर्तते। एवं छिन्द्या उस इत्यत्रापि अर्थवत् वर्तते। अतः एतस्य प्रवृत्ति अत्र न भवितुमर्हति। तदा उच्यते एवं तर्हि लक्षण प्रतिपदयोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम्। एषा परिभाषा अत्र युज्यते। अनया परिभाषा इह न भविष्यति। तदा उच्यते भवतु नाम अत्र अपदान्तात् इत्यस्य उत्तरार्थं ग्रहणं वर्तते। उत्तरार्थं तर्हि अपदान्त ग्रहणं कर्तव्यम्। अतो गुणे इत्यत्र अपदान्तात् यथा अत्र पररूपं भवेत् इति कृत्वा अत्र अतो गुणे इति सूत्रे अपदान्त इति पदस्य अपदान्तात् इति पदस्य अनुवृत्त्यर्थत्वम् अत्र क्रियते। तेन किं भवति दण्डाग्रम क्षोपाग्रम अत्र न भवति। एवं अत्र उच्यते। अत्र अर्थवत् ग्रहणम् इति विषये किमर्थम् अत्र उक्तं वर्तते अर्थवत् ग्रहणानर्थकस्य का उसरा कोस्रा इत्यत्र विषये। तदा उच्यते अत्र उस्र शब्दः अव्युत्पन्न प्रातिपदिकं वर्तते। अव्युत्पन्न प्रातिपदिकम् उस्र शब्दः तद्घटकः यः उस वर्तते सः अर्थवान् नास्ति। अतः तत्र प्रवृत्तिर्न भवति का उसरा उसरा इत्यत्र। का इति अर्थवान् वर्तते किन्तु उसरा घटकः यः उसः अर्थवान् न वर्तते। अतः अत्र प्रवृत्तिर्न भवति। किन्तु अत्र उच्यते नैषा परिभाषा अत्र भवति। अन्यथा अत्र भिन्द्या उस इत्यत्रापि दोषः स्यात्। तर्हि लक्षण प्रतिपदोक्तस्य ग्रहणम् इति अनया परिभाषा कार्यमुच्यते। यतो हि तात्पर्यम् एवम् अस्ति प्रयोजनानुवर्ति प्रमाणं भवति। अतः अनित्यत्वात् अस्याः परिभाषायाः तच्च अनित्यत्वम् अत्रिंत्रिचोर भेदेन उपादानेन अरवादेश त्रिनिवृत्त्यर्थेन एतस्य ज्ञापनं वर्तते। नित्यत्वे हि अनर्थक्यात् अरवादेश ग्रहण अप्रसंगात् तन्निवृत्तेः सिद्धत्वात्। बिन्दु इत्यत्र किं भवति अनागमकानां सागमकाः आदेशाः भवन्ति इति न्यायात् सुडादेः प्रत्यस्यार्थवत्वं वर्तते न तदेकदेशस्य। यदा तु अर्थवतः ह्यागमः तद्गुणीभूता तद्ग्रहणेन गृहीत इति न्यायः तदा अर्थवत्वेमेव उसः ग्रहणं भवति। अत्र उसः अर्थवत्वमेव अस्ति। एवं रूपेण अत्र प्रपञ्चितमस्ति। अग्रे तावत् अपरं सूत्रं वर्तते अव्यक्तानुकरणस्यात् इतौ। एतस्य सूत्रस्य विषये अत्र काशिकाकारः कथयति यत् अव्यक्तम् इत्यस्य तात्पर्यं भवति अपरिस्फुटवर्णम्। यस्य वर्णस्य उच्चारणे नादेव
वर्णप्रतीतिः स्फुटरीत्या न भवति तत् अव्यक्तम् इत्युच्यते। तदनुकरणं परिस्फुट वर्णमेव केनचित् सादृश्येन तद् अव्यक्तम् अनुकरोति तस्य यः अत् शब्दः तस्मात् इतौ पूर्वपरयोः स्थाने पररूपमेकादेशः भवति इति सूत्रार्थः सम्पद्यते। अर्थात् अव्यक्तः यः ध्वनिः तस्य यः अनुकरणं परिस्फुट वर्ण रूपं यत् वर्तते सादृश्यात्। यथा अत्र कस्मिंश्चित् पीठे आघाते सति खट्खट् इति शब्दः भवति, पट्पट् इति शब्दः भवति। तो पट पट इति खट्खट् इति ये शब्दाः वर्तन्ते ते तस्य ध्वनेः अनुकरण स्वरूपं तेषां वर्तते। केनचित् सादृश्येन तद्व्यक्तम् अनुकरोति तस्य यः तद्घटकः अत् शब्दः तस्मात् अत् शब्दात् इति शब्दे परे पूर्वपरयोः स्थाने पररूपमेकादेशः भवति। यथा पठत् इति पठिति भवति। पठत् इति अव्यक्तध्वनेः अनुकरणं तथा इति शब्दः परे वर्तते। अतः अत्र पररूपं भवति न पठिति इति भवति। अत्र टेः पररूपता जायते। अत् इति टी भवति पठत् इत्यत्र इति शब्दे पर रूपे सते अत् इति घटकस्य इ इत्यनयोः स्थाने अत्र इ इति पररूपं जायते न पठिति रूपं सते भवति। एवं घटत् इति घटिति, झटत् इति झटिति, क्षमित इति क्षमिति एवं भूतानि एतानि उदाहरणानि अत्र वर्तन्ते। अव्यक्तानुकरणस्य इति कथनस्य कः आशयः, किमर्थम् एतत् कृतं भवति। यथा जगत् इति जगति, जगत् इति कस्यापि अनुकरणं न भवति। अव्यक्तस्य व्यक्तस्य यत् स्वरूपं तत् वर्तते, अतएव अत्र न भवति। एवम् अत इति किम्? अत अव्यक्तानुकरणस्यात् इतौ इति वर्तते। अत्र अत् इत्यः इति परे भवति अत्र पररूपम्। तो मयट इति मडिति, मरट इति मर्डिति। अत्र मरट इत्यत्र किं वर्तते? अत्र अत् इति स्वरूपं नास्ति, अट् इति स्वरूपं वर्तते। अतः अत्र पररूपं भवति। इतौ इति किम्? इति शब्दः परे भवतु चेत् नोच्यते तर्हि पठत् अत्र अत्र पररूप प्रसंगः स्यात्। अतएव अत्र इतौ इत्युच्यते। अनेकाचिति वक्तव्यम्। सः शब्दः अनुकरण शब्दः यः वर्तते सः अनेकाच भवति। तेन यः एकाच वर्तते तत्र न प्रवर्तते। यथा स्रत् इति स्रदिति अत्र पररूपं न भवति। एवं घटदिति गम्भीरमम्बुदैर्नदितम् इति नकारान्तम् एतदनुकरणं द्रष्टव्यम्। घटदिति इति कथम्? अत्र घटति इति गम्भीरमम्बुदैर्नदितम्, अत्र दकारान्तम् एतत् अनुकरणं वर्तते, अतः अत्रापि न भवति। तो एवं रीत्या एतस्य सूत्रस्य विचारः काशिका ग्रन्थे जातः। अधुना वयं पश्यामः भाष्यग्रन्थं। भाष्यकारः एतद् विषये किं कथयति? सः कथयति इतौ अनेकाच ग्रहणं श्रदर्थम्। इतौ परे अत्र यः शब्दः अव्यक्तानुकरण रूपः वर्तते सः अनेकाच भवतु। तस्मात् इति शब्दे परे पररूप विधानं भवति अनेन सूत्रेण। इतौ अनेकाच ग्रहणं कर्तव्यम् इत्येव भाष्यकारः अत्र कथयति। किं प्रयोजनं? श्रदर्थं। श्रत् इति शब्द विषये एतस्य स्वरूपं वर्तते। तेन श्रदिति अत्र न भवति। अग्रे तावत् सूत्रं वर्तते नाम्रेडितान्तस्य तु वा इति सूत्रमस्ति। एतत् सूत्रस्य विषये अत्र काशिकाकारः कथयति अव्यक्तानुकरणस्य अम्रेडितस्य
यह अत शब्दः इतौ परे तस्य पररूपं न भवति। तस्य यह अन्त्यः तकारः तस्य वा भवति। अर्थात अव्यक्तानुकरणस्य आम्रेडितस्य इत्युक्ते यत्र द्वित्वविधानं भवति तत्र द्वित्वस्य यत् परं स्वरूपम् अपरं स्वरूपम् इति वक्तव्यं वर्तते अथवा परं स्वरूपं तस्य आम्रेडित संज्ञा भवति। तस्य परमाम्रेडितम् इति सूत्रेण। तो आम्रेडितस्य यह अत शब्द अर्थात आम्रेडित घटकः यह अत शब्दः तस्मात् इतौ परे यदा भवति तस्य पररूपं न भवति। तस्य यो अन्त्यः तकारः तस्य विकल्पेन भवति। यथा पठत् पठत् इति रूपं वर्तते। पठत् पठत् इति तत्र तकार घटके तकारं केवलम् आदायपरूपं भवति। तेन पठत् पठेति इति भवति, पठत् पठिति इति न भवति। अर्थात अत समुदायम् आदायपरूपं न भवति, केवलं तकारम् आदायपरूपं भवति। तत्परूपं विकल्पेन भवति। तेन पठत् पठदिति पठत् पठेति इति भवति। प्रश्नः भवति पठत् पठत् इत्यत्र कथं द्वित्वम्? तदा काशिकाकारः भवति नित्य वीप्सयोः इति अत्र द्वित्वं भवति। यदा तु समुदायानुकरणं तदा भवत्येव पररूपम्। अर्थात् सम्पूर्णस्य द्वित्वस्य पठत् पठत् इति समुदायस्य यदा अनुकरणं तदा तु भवति पररूपं। तेन पठत् पठेति करोति इति भवति। तदा नित्यं भवति इत्यर्थः। तो एवं रीत्या एतस्य सूत्रस्य व्याख्यानं काशिका ग्रन्थे जातम्। अधुना वयं पश्यामः अत्र भाष्य ग्रन्थं नामेरितस्यान्ते सतुवा इति सूत्रस्य। अत्र उक्तं वर्तते नित्यम् आम्रेडिते डाचि पररूपं कर्तव्यं पठत् पठायति। अत्र आम्रेडिते डाचि नित्यं पररूपं कर्तव्यम्। तो अत्र पठत् पठायति पठ पठायति इत्यत्र तो नित्यम् आम्रेडिते डाचि इति वार्तिकात् अत्र सूत्रे कैश्चित् प्रक्षिप्तम् इति कैयटः वदति एतस्य नित्यम् आम्रेडिते डाच् इति विषये। नित्यं डाच् इति पररूपं कर्तव्यम् इत्यत्र नित्यं डाच् इति यद्वार्तिकम् तो अत्र सूत्रे कैश्चित् प्रक्षिप्तम् अर्थात् वस्तुतः एतत् सूत्र संबद्धम् एतद् वार्तिकं नास्ति इति वदति। अत्र पठ पठायति इत्यत्र द्वयोरार्धा दनिटौ डाच् इस सूत्रेण अत्र डाच् प्रत्ययः भवति। तेन पठ पठा इति भवति। तस्मात् अत्र धातु संज्ञायां जातायां स्वादिकाये कृते सति पठ पठा इति रूपं जायते। अग्रे तावत् अपरं वार्तिकं भवति अकारान्तानुकरणात् वा अथवा अकारान्तम् एतत् अनुकरणम् अर्थात् पठ पठ इति एवं रूपम् अनुकरणं वर्तते। भवेत् सिद्धं यदा अकारान्तं यदा अकारान्तं भवति तदा सिद्धं भवति। यदा तु खलु अच्छब्दान्तं तदा न सिद्ध्यति। अतः अत्र पठ पठ इत्येव स्वरूपम् एतस्य स्वीकरणीयम्। विचित्राः तद्धितवृत्तयः नातः तद्धिता उत्पद्यते। तद्धितवृत्तयः विचित्राः इति कथनस्य कः आशयः? तत्रुच्यते प्रयोगमूलत्वात् अस्य शास्त्रस्य प्रयोगाभावे अप्रवृत्तिः इति भावः इति कैयटः वदति। अत्र वैचित्र्यम् एवमेव यत् प्रयोगमूलत्वात् अस्य शास्त्रस्य इदं यत् शास्त्रं वर्तते व्याकरणशास्त्रं तत् प्रयोगमूलं वर्तते। यत्र यादृशः प्रयोगः दृश्यते तादृशं तस्य व्युत्पादनं क्रियते शास्त्रेण। अत्र प्रयोगाभावे
तत्र अप्रवृत्तिरपि भवति, तत्र तस्मिन् विषये तस्य शास्त्रस्य प्रवृत्तिर्नैव जायते इति तात्पर्यम्। एवं रूपेण एतस्य सूत्रविषये व्याख्यानं सम्पद्यते। अग्रे तावत् सूत्रं वर्तते अकस्सवर्णे दीर्घः। अकस्सवर्णे दीर्घः इति यत् सूत्रं वर्तते तद्विषये प्रतिपादयति काशिकाकारः। सः कथयति अकस्सवर्णे च परतः पूर्वपरयोः स्थाने दीर्घ एकादेशः भवति। अत्र अकः इत्यत्र अकारः, इकारः, उकारः, ऋकारः, लृकारः इति पंचवर्णाः आयान्ति अख प्रत्याहारे। अतएव अत्र पंच तावत् प्रयोगः अपि भवन्ति एवं रूपेण, यथा अकारमादाय दण्ड धन अग्रम दण्डाग्रम, दधीन्द्र दधिधन इन्द्रः दधीन्द्रः, मधुधन उदके इति मधुदके, होत्रिधन ऋष्य इति होत्रिष्यः होत्रीष्यः, एवं होत्रिधन लृकारः इति होत्रीकारः इत्यपि भवति। एवं भूता एते प्रयोगाः अत्र दत्ताः भवन्ति। अकः इति किम्? अग्नये, तत्र अग्नि ए इत्यवस्थायाम्, अत्र घेरङ् इति गुणात् प्राक् अग्नि ए इत्यवस्थायाम् अत्र तत्र किं न क्षम्यतां, तत्र अग्नये इति अतः अकस्सवर्णे च परे अग्निघटकः इकारः वर्तते, तथा सवर्णः अत्र एकारः न भवति इति कृत्वा अत्र न प्रवर्तते दीर्घः। तेन गुणे सति आयादेशे अग्नि इति जायते। सवर्णे इति किं? दध्यत्र, दधिधन अत्र इत्यत्र। अकः अकि परे तु वर्तते किन्तु सवर्णः अच नास्ति इति कृत्वा अत्र न प्रवर्तते। अचीत्येव अचि परे भवति, केवलं सवर्णः भवतु तदा न भवितुमर्हति। यथा कुमारी शेते, अत्र सवर्णः तु शकारः वर्तते इकारस्य, किन्तु सः अस्य नास्ति इति कृत्वा अत्र सूत्रं न प्रवर्तते। नाझलौ इत्यत्र यदा अच इति प्रत्याहार ग्रहणं, तत्र ग्रहणशास्त्रस्य अब अनिर्वृत्तत्वात् सवर्णा न गृह्यन्ते। तो ग्रहणशास्त्र तत्र अविनिर्वृत्तं न भवति इत्यनेन सवर्णा न गृह्यन्ते इति सवर्णत्वम् ईकारशकारयोः अप्रतिषिद्धं भवति। तेन अत्र तथा प्रसंगः अत्र कृतः वर्तते। सवर्ण दीर्घत्वे रीते री वा वचनम्, अर्थात ऋकारात् री इति परे, री इत्यनेन रकार घटके ऋकार इति स्वरस्य री वा इति भवति। ऋति सवर्णे पर घृते तत्र री वा भवति इति वक्तव्यम्। होत्रीकारः यदा न री तदा दीर्घ एव होत्रीकारः इति भवति। एवं लृत् सवर्णे ल्रीवा वचनम्, लृत् सवर्णे ल्रीवा भवति इति वक्तव्यम्। होत्रिलिकारः होत्लीकारः होत्रीकारः इति उभयं रूपं भवति। ऋकार लिकारोः सवर्ण संज्ञा विधिः उक्तः। ऋलिवर्णो सावर्णमिथं वाच्यम् इति सूत्रेण वार्तिकेन अत्र कृतं वर्तते। दीर्घपक्षे तु समुदायान्तरतमस्य लृवर्णस्य दीर्घस्य अभावात् ऋकारः एव तत्र क्रियते। तो एवं रूपेण एतस्य सूत्रस्य व्याख्यानम् अत्र जातं वर्तते काशिका रीत्या। अधुना वयं भाष्य रीत्या वदामः। भाष्यकारः अधिकं तु एतस्मिन् विषये न किमपि कथयति, तथापि एतत् वार्तिकद्वये विषये कथयति। प्रथमं यद्वार्तिकं सवर्णदीर्घत्वे रीतिरिवा वचनं, सवर्णदीर्घेत्वे
रीति रीवा भवती इति वक्तव्यो होत्रिकारा होत्रीकारा एवं रूपेण अर्थात री ली इत्येतयोः संवृतत्वात् विवृताभ्याम ऋकार लिकाराभ्याम असावरण्यात् अधिग्रहणेन अग्रहणात् अर्ध तृतीया मात्रादवा उकालत्वाभावात् दीर्घ संज्ञायाः अभावात् एतद् वचनं पृथक्तया कथितं वर्तते एतस्मिन् सूत्रे इति कैयटेन उपपादितम्। एवमेव लृत ल्रीवा इति वर्तते भाष्यम्। लृवर्णात् लृ परे विकल्पेन अत्र लृ इति आदेशः भवति तेन होत् लृकारः इति रूपं जायते पक्षे दीर्घे सति होत्रीकारः इत्येव भवति। तो एवं रीत्या एतस्य सूत्रस्यापि व्याख्यानं सम्पद्यते। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।